करुणानिधान मंगलदायक वीर हनुमान मंगलो भूमि पुत्रश्चरुणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगाना कृपाकरः धरात्मजकुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः विष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धा पठेत् नरं न जायते तस्य धनो शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत्पठनीयं सदा नभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वानमामि ममाशेषमृणमाशु विनाशय ऋणरोगादिदारिद्र्यं यचानेयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् शक्रविष्णूनामनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यस्तोति च धरासुतं महती श्रियमाप्नोति हि परो धनदो युवा मङ्गलमूर्ति मारुतिनन्दन सकलमङ्गलमूलनिकन्दन रणमोचक करुणानिधान मंगलदायक वीर हनुमान मंगलो भूमि पुत्रश्चरुणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगाना कृपाकरः धरात्मजकुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः विष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धा पठेत् नरं न जायते तस्य धनो शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत्पठनीयं सदा नभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वानमामि ममाशेषमृणमाशु विनाशय ऋणरोगादिदारिद्र्यं यचानेयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजिता
तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्च शक्रविष्णूनामनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यस्तोति च धरासुतं महती श्रियमाप्नोति हि परो धनदो युवा मङ्गलमूर्ति मारुतिनन्दन सकलमङ्गलमूलनिकन्दन रणमोचक करुणानिधान मङ्गलदायक वीर हनुमान मङ्गलो भूमे पुत्रश्चरुणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगाना कृपाकरः धरात्मजकुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः विष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धा पठेत् नृणं न जायते तस्य धनो शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत्पठनीयं सदा नभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषमृणमाशु विनाशय ऋणरोगादिदारिद्र्यं यचानेयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्च शक्रविष्णूनामनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यस्तोति च धरासुतं महती श्रियमाप्नोति हि परो धनदो युवा ॐ हनुमते नमः ॐ मङ्गलाय नमः इति श्रीरुणमोचक मङ्गलस्तोत्रम्